अथ त्र्यशीतितमं दशकम् रामेऽथ गोकुलगते प्रमदा प्रसक्ते हूतानुपेत यमुनादमने मदान्धे स्वैरं समारमति सेवकवादमूढः दूतं न्ययुङ्क्त तव पौण्ड्रकवासुदेवः नारायणोऽहमवतीर्ण इहास्मि भूमौ धत्से किल त्वमपि मामकलक्षणानि उत्सृज्यतानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसितः सभायां दूतेऽथया तवति यादवसैनिकैस्त्वं यातो ददर्शिथ वपुः किल पौण्ड्रकीयं तापेन वक्षसि कृतं कमनल्पमूल्यश्रीकौस्तुभं मकरकुण्डलपीतचेलम् कालायसं निजसुदर्शनमस्य तोस्य कालानलोत्करकिरेण सुदर्शनेन शीर्षं च कर्तिथममर्दिथ चास्य सेनां तन्मित्रकाशिपशिरोऽपि च कर्थकाश्यां जाल्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमतिश्चिरं सः सायुज्यमेव भवदैक्यधियागतोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयात् काशीश्वरस्य तनयोऽथ सुदक्षिणाख्यः सर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलं कमपि बाणरणातिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चत् तालप्रमाणचरणामखिलं दहन्तीं कृत्या विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नोचलितो विभो त्वं पार्श्वस्थमाशु विससर्जिथ कालचक्रम् अभ्यापतत्यमितधाम्नि भवन्महास्त्रे हा हेति विद्रुतवती खलु घोरकृत्या रोषात् सुदक्षिणमदक्षिणचेष्टितं तं उप्लोषचक्रमपि काशीपुरीमधाक्षीत् स खलु विविदो रक्षोघाते कृतोपकृतिः पुरा तव तु कलया मृत्युं प्राप्तुं तदा खलतङ्गतः नरकसचिवो देशक्लेशं सृजन्नगरान्तिके झटिति हलिना युध्यन्नद्धा पपाततलाहतः साम्बं कौरव्यपुत्रे हरणनियमितं सान्त्वनार्थी कुरुणा यातस्तद्वाक्यरोषो धृतकरिनगरो मोचयामास रामः ते घात्याः पाण्डवेयैरिति यदुपृतनां नामुचस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे श्री हरये नमः।